ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिर्हरतिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुष्पञ्चाशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं तत्र अन्धदृष्ट्युपघाते इति धातोः रूपाणि लिट आरभ्य सर्वाणि अग्रे च उक्तवन्तः। तदनन्तरम् उपसंहारार्थे अपि अयं धातुः भवति इत्यपि पठितमासीत्। ततः दण्डनिपातने अङ्कपदे लक्षणे च पुनश्च दण्ड एवं तदनन्तरम् अङ्ग इति धातुः अपि पठितः। सुखदुःखतत्क्रियायां रस आस्वादनस्नेहनयोः व्ययवित्तसमुत्सर्गे रूपक्रियायां छेदद्वैधीकरणे इति एते धातवः गते पाठे पठिताः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सुखदुःखतत्क्रियायां सुखानुकूले दुःखानुकूले च व्यापारे इत्यर्थः। सुखदुःखेति प्रातिपदिकाभ्यां तत्करोति इत्यर्थे णिच् स्यादिति यावत् प्रातिपदिकाद्धात्वर्थे इत्येव आभ्यां णिजित्याहुः इति तत्र पठितम्। ततः अग्रे पठनीयं वर्तते। एतावत्पर्यन्तः व्याख्याभागः एतावांश्च विषयः गते चतुष्पञ्चाशे पाठे प्रवृत्तः। अधुना तावत् अस्मत्क्रमे चुरादिप्रकरणस्यास्य पञ्चपञ्चाशः पाठः अग्रे आरब्धो भवति। अत्र अग्रे अग्रिमः धातुः द्रष्टव्यः वर्तते छद अपवारणे इति। इत्येके नाम एतं धातुमपि अत्र केचन पठन्ति। छेद इति तु गतधातुः अस्ति एव, छद इत्यपि अस्ति। एवं चेत् छदयति इति एकं रूपं मूले प्रदत्तं वर्तते। छद इत्येतस्मात् णिजि अल्लोपे अल्लोपस्य स्थानिवद्भावे उपधावृद्ध्यभावे च छदि इति धातुः अत्र भवति। अस्य लटिपरस्मैपदपक्षे छदयति छदयतः छदयन्ति छदयसि छदयथः छदयथ छदयामि छदयावः छदयामः। आत्मनेपदपक्षे छदयते छदयेते छदयन्ते छदयसे छदयेथे छदयध्वे छदये छदयावहे छदयामहे। ततः लिटिपरस्मैपदपक्षे छदयाञ्चकार छदयाञ्चक्रतुः छदयाञ्चक्रुः छदयाञ्चकर्थ छदयाञ्चक्रतुः छदयाञ्चक्र छदयाञ्चकार छदयाञ्चकर छदयाञ्चकृव छदयाञ्चकृम। ततः भुविलिटि छदयां बभूव छदयां बभूविध छदयां बभूवथुः छदयां बभूवुः छदयां बभूविथ छदयां बभूवथुः छदयां बभूव छदयां बभूव छदयां बभूविव छदयां बभूविम। असिलिटि छदयामास छदयामासतुः छदयामासुः छदयामासिथ छदयामासतुः छदयामास छदयामास छदयामासिव छदयामासिम। ततः आत्मनेपदपक्षे छदयाञ्चक्रे छदयाञ्चक्राते छदयाञ्चक्रिरे छदयाञ्चकृषे छदयाञ्चक्राथे छदयाञ्चकृढ्वे छदयाञ्चक्रे छदयाञ्चकृवहे छदयाञ्चकृमहे। ततः
लुटि परस्मैपदपक्षे छदयिता छदयितारौ छदयितारः छदयितासि छदयितास्थः छदयितास्थ छदयितास्मि छदयितास्वः छदयितास्मः आत्मनेपदपक्षे छदयिता छदयितारौ छदयितारः छदयितासे छदयितासाथे छदयिताध्वे छदयिताहे छदयितास्वहे छदयितास्महे। ततः लृटि परस्मैपदपक्षे छदयिष्यति छदयिष्यतः छदयिष्यन्ति छदयिष्यसि छदयिष्यथः छदयिष्यथ छदयिष्यामि छदयिष्यावः छदयिष्यामः आत्मनेपदपक्षे छदयिष्यते छदयिष्येते छदयिष्यन्ते छदयिष्यसे छदयिष्येथे छदयिष्यध्वे छदयिष्ये छदयिष्यावहे छदयिष्यामहे। ततः लोटि परस्मैपदपक्षे छदयतु छदयतात् छदयतां छदयन्तु छदय छदयतात् छदयतं छदयत छदयानि छदयाव छदयाम आत्मनेपदपक्षे छदयतां छदयेतां छदयन्तां छदयस्व छदयेथां छदयध्वं छदयै छदयावहै छदयामहै। ततः लङि परस्मैपदपक्षे अच्छदयत् अच्छदयताम् अच्छदयन् अच्छदयः अच्छदयतम् अच्छदयत अच्छदयम् अच्छदयाव अच्छदयाम आत्मनेपदपक्षे अच्छदयत अच्छदयेताम् अच्छदयन्त अच्छदयथाः अच्छदयेथाम् अच्छदयध्वम् अच्छदये अच्छदयावहि अच्छदयामहि। ततः विधिलिङि परस्मैपदपक्षे छदयेच्छदयेतां छदयेयुः छदयेः छदयेतं छदयेत छदयेयं छदयेव छदयेम आत्मनेपदपक्षे छदयेत छदयेयातां छदयेरन् छदयेथाः छदयेयाथां छदयेध्वं छदयेय छदयेवहि छदयेमहि। आशीलिङि परस्मैपदपक्षे छद्यात् छद्यास्तां छद्यासुः छद्याः छद्यास्तं छद्यास्त छद्यासं छद्यास्व छद्यास्म आत्मनेपदपक्षे छदयिषीष्ट छदयिषीयास्तां छदयिषीरन् छदयिषीष्ठाः छदयिषीयास्थां छदयिषीध्वं छदयिषीय छदयिषीवहि छदयिषीमहि। ततः लुङि परस्मैपदपक्षे अचच्छदत् अचच्छदताम् अचच्छदन् अचच्छदः अचच्छदतम् अचच्छदत अचच्छदम् अचच्छदाव अचच्छदाम आत्मनेपदपक्षे अचच्छदत अचच्छदेताम् अचच्छदन्त अचच्छदता अचच्छदथाः अचच्छदेथाम् अचच्छदध्वम् अचच्छदे अचच्छदावहि अचच्छदामहि। ततः लृङि परस्मैपदपक्षे अच्छद अच्छदयिष्यत् अच्छदयिष्यताम् अच्छदयिष्यन् अच्छदयिष्यः अच्छदयिष्यतम् अच्छदयिष्यत अच्छदयिष्यम् अच्छदयिष्याव अच्छदयिष्याम आत्मनेपदपक्षे अच्छदयिष्यत अच्छदयिष्येताम् अच्छदयिष्यन्त अच्छदयिष्यथाः अच्छदयिष्येथाम् अच्छदयिष्यध्वम् अच्छदयिष्ये अच्छदयिष्यावहि अच्छदयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे धातुः दृश्यते लाभप्रेरणे प्रेरणार्थकः अयं धातुः भवति। तत्र णिचि अलोपे च सति लाभि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे लाभयति लाभयतः लाभयन्ति लाभयसि लाभयथः लाभयथ लाभयामि लाभयावः लाभयामः आत्मनेपदपक्षे लाभयते लाभयेते लाभयन्ते लाभयसे लाभयेथे लाभयध्वे लाभये लाभयावहे लाभयामहे लिटि परस्मैपदपक्षे लाभयाञ्चकार लाभयाञ्चक्रतुः लाभयाञ्चक्रुः लाभयाञ्चकर्थ लाभयाञ्चक्रतुः लाभयाञ्चक्र लाभयाञ्चकार लाभयाञ्चकर लाभयाञ्चकृव लाभयाञ्चकृम। ततः भुविलिटि लाभयां बभूव लाभयां बभूवतुः लाभयां बभूवुः लाभयां बभूविथ लाभयां बभूवथुः लाभयां बभूव लाभयां बभूव लाभयां बभूविव लाभयां बभूविम। असिलिटि लाभयामास लाभयामासतुः लाभयामासुः लाभयामासिथ लाभयामासथुः लाभयामास लाभयामास लाभयामासिव लाभयामासिम आत्मनेपदपक्षे
लाभयाञ्चक्रे लाभयाञ्चक्राते लाभयाञ्चक्रिरे लाभयाञ्चकृषे लाभयाञ्चक्राथे लाभयाञ्चकृड्भे लाभयाञ्चक्रे लाभयाञ्चक्रुवहे लाभयाञ्चकृमहे। ततः लूटि परस्मैपदपक्षे लाभयिता लाभयितारौ लाभयितारः लाभयितासि लाभयितासा लाभयितासि लाभयितास्थः लाभयितास्था लाभयितास्मि लाभयितास्वः लाभयितास्मः। आत्मनेपदपक्षे लाभयिता लाभयितारौ लाभयितारः लाभयितासे लाभयितासाथे लाभयिताद्धे लाभयिताहे लाभयितास्वहे लाभयितास्महे। लृटि परस्मैपदपक्षे लाभयिष्यति लाभयिष्यतः लाभयिष्यन्ति लाभयिष्यसि लाभयिष्यथः लाभयिष्यथः लाभयिष्यामि लाभयिष्यावः लाभयिष्यामः। आत्मनेपदपक्षे लाभयिष्यते लाभयिष्येते लाभयिष्यन्ते लाभयिष्यसे लाभयिष्येथे लाभयिष्यद्भे लाभयिष्ये लाभयिष्यावहे लाभयिष्यामहे। ततः लोटि परस्मैपदपक्षे लाभयतु लाभयतात् लाभयतां लाभयन्तु लाभय लाभयतात् लाभयतं लाभयता लाभयानि लाभयाव लाभयामः। आत्मनेपदपक्षे लाभयतां लाभयेतां लाभयन्तां लाभयस्व लाभयेथां लाभयध्वं लाभयै लाभयावहै लाभयामहै। ततः लङि परस्मैपदपक्षे अलाभयत् अलाभयताम् अलाभयन् अलाभयः अलाभयतम् अलाभयता अलाभयम् अलाभयाव अलाभयाम। आत्मनेपदपक्षे अलाभयता अलाभयेताम् अलाभयन्ता अलाभयथाः अलाभयेथाम् अलाभयध्वम् अलाभये अलाभयावहि अलाभयामहि। ततः विद्लिङि परस्मैपदपक्षे लाभयेत् लाभयेतां लाभयेयुः लाभयेः लाभयेतं लाभयेता लाभयेयं लाभयेव लाभयेन। आत्मनेपदपक्षे लाभयेता लाभयेयातां लाभयेरन् लाभयेथाः लाभयेयाथां लाभयेध्वं लाभयेय लाभयेवहि लाभयेमहि। ततः आशीलिङि परस्मैपदपक्षे लाभ्यात् लाभ्यास्तां लाभ्यासुः लाभ्याः लाभ्यास्तं लाभ्यास्ता लाभ्यासं लाभ्यास्व लाभ्यास्म। आत्मनेपदपक्षे लाभयिषीष्ट लाभयिषीयास्तां लाभयिषीरन् लाभयिषीष्ठाः लाभयिषीयास्थां लाभयिषीध्वं लाभयिषीय लाभयिषीवहि लाभयिषीमहि। लुङि परस्मैपदपक्षे अललाभत् अललाभताम् अललाभन् अललाभः अललाभतम् अललाभत अललाभम् अललाभाव अललाभाम। आत्मनेपदपक्षे अललाभता अललाभेताम् अललाभन्ता अललाभथाः अललाभेथाम् अललाभध्वम् अललाभे अललाभावहि अललाभामहि। ततः लृङि परस्मैपदपक्षे अलाभयिष्यत् अलाभयिष्यताम् अलाभयिष्यन् अलाभयिष्यः अलाभयिष्यतम् अलाभयिष्यता अलाभयिष्यम् अलाभयिष्याव अलाभयिष्याम। आत्मनेपदपक्षे अलाभयिष्यता अलाभयिष्येताम् अलाभयिष्यन्त अलाभयिष्यथाः अलाभयिष्येथाम् अलाभयिष्यध्वम् अलाभयिष्ये अलाभयिष्यावहि अलाभयिष्यामहि। अग्रे धातुः वर्तते व्रणगात्रविचूर्णने इति। नाम तत्र व्रणविशेषकरणार्थे अयं धातुः भवति। अत्र णिचि अलोपे च सति व्रणि इति धातुः भवति। अतः अत्र अलोपस्य स्थाने वद्भावात् उपतः वृद्धिस्तु न शङ्क्या। अस्तु रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे आम् व्रणयति व्रणयतः व्रणयन्ति व्रणयसि व्रणयथः व्रणयथ व्रणयामि व्रणयावः व्रणयामः। सकर्मकः एव एषोऽपि धातुः।
ततः आत्मनेपदपक्षे व्रणयते व्रणयेते व्रणयन्ते व्रणयसे व्रणयेथे व्रणयध्वे व्रणये व्रणयावहे व्रणयामहे। लिटि परस्मैपदपक्षे व्रणयाञ्चकार व्रणयाञ्चक्रतुः व्रणयाञ्चक्रुः व्रणयाञ्चकर्थ व्रणयाञ्चक्रतुः व्रणयाञ्चक्र व्रणयाञ्चकार व्रणयाञ्चकर व्रणयाञ्चकृव व्रणयाञ्चकृम। ततः भूलिटि व्रणयां बभूव व्रणयां बभूवतुः व्रणयां बभूवुः व्रणयां बभूविथ व्रणयां बभूवथुः व्रणयां बभूव व्रणयां बभूव व्रणयां बभूविव व्रणयां बभूविम। ततः असिलिटि व्रणयामास व्रणयामासतुः व्रणयामासुः व्रणयामासिथ व्रणयामासथुः व्रणयामास व्रणयामास व्रणयामासिव व्रणयामासिम। आत्मनेपदपक्षे व्रणयाञ्चक्रे व्रणयाञ्चक्राते व्रणयाञ्चक्रिरे व्रणयाञ्चकृषे व्रणयाञ्चक्राथे व्रणयाञ्चकृध्वे व्रणयाञ्चक्रे व्रणयाञ्चकृवहे व्रणयाञ्चकृमहे। ततः भूलिटि क्षन्तव्यः लुटि परस्मैपदपक्षे व्रणयिता व्रणयितारौ व्रणयितारः व्रणयितासि व्रणयितास्थः व्रणयितास्थ व्रणयितास्मि व्रणयितास्वः व्रणयितास्मः। आत्मनेपदपक्षे व्रणयिता व्रणयितारौ व्रणयितारः व्रणयितास्ये व्रणयितासाथे व्रणयिताध्वे व्रणयिताहे व्रणयितास्वहे व्रणयितास्महे। लृटि परस्मैपदपक्षे व्रणयिष्यति व्रणयिष्यतः व्रणयिष्यन्ति व्रणयिष्यसि व्रणयिष्यथः व्रणयिष्यथ व्रणयिष्यामि व्रणयिष्यावः व्रणयिष्यामः। आत्मनेपदपक्षे व्रणयिष्यते व्रणयिष्येते व्रणयिष्यन्ते व्रणयिष्यसे व्रणयिष्येथे व्रणयिष्यध्वे व्रणयिष्ये व्रणयिष्यावहे व्रणयिष्यामहे। ततः लोटि परस्मैपदपक्षे व्रणयतु व्रणयतात् व्रणयतां व्रणयन्तु व्रणय व्रणयतात् व्रणयतं व्रणयत व्रणयानि व्रणयाव व्रणयाम। आत्मनेपदपक्षे व्रणयतां व्रणयेतां व्रणयन्तां व्रणयस्व व्रणयेथां व्रणयध्वं व्रणयै व्रणयावहै व्रणयामहै। ततः लङि परस्मैपदपक्षे अव्रणयत् अव्रणयताम् अव्रणयन् अव्रणयः अव्रणयतम् अव्रणयत अव्रणयम् अव्रणयाव अव्रणयाम। आत्मनेपदपक्षे अव्रणयत अव्रणयेताम् अव्रणयन्त अव्रणयथाः अव्रणयेथाम् अव्रणयध्वम् अव्रणये अव्रणयावहि अव्रणयामहि। ततः विधिलिङि परस्मैपदपक्षे व्रणयेत् व्रणयेतां व्रणयेयुः व्रणयेः व्रणयेतं व्रणयेत व्रणयेयं व्रणयेव व्रणयेम। आत्मनेपदपक्षे व्रणयेत व्रणयेयातां व्रणयेरन् व्रणयेथाः व्रणयेयाथां व्रणयेध्वं व्रणयेय व्रणयेवहि व्रणयेमहि। ततः आशीलिङि परस्मैपदपक्षे व्रण्यात् व्रण्यास्तां व्रण्यासुः व्रण्याः व्रण्यास्तं व्रण्यास्त व्रण्यासं व्रण्यास्व व्रण्यास्म। आत्मनेपदपक्षे व्रणयिषीष्ट व्रणयिषीयास्तां व्रणयिषीरन् व्रणयिषीष्ठाः व्रणयिषीयास्थां व्रणयिषीध्वं व्रणयिषीय व्रणयिषीवहि व्रणयिषीमहि। ततः लुङि परस्मैपदपक्षे अवव्रणत् अवव्रणताम् अवव्रणन् अवव्रणः अवव्रणतम् अवव्रणत अवव्रणम् अवव्रणाव अवव्रणाम। आत्मनेपदपक्षे अवव्रणत अवव्रणेताम् अवव्रणन्त अवव्रणथाः अवव्रणेथाम् अवव्रणध्वम् अवव्रणे अवव्रणावहि अवव्रणामहि। ततः आशीलिङि क्षन्तव्यः लृङि परस्मैपदपक्षे अव्रणयिष्यत् अव्रणयिष्यताम् अव्रणयिष्यन् अव्रणयिष्यः अव्रणयिष्यतम् अव्रणयिष्यत अव्रणयिष्यम् अव्रणयिष्याव अव्रणयिष्याम। आत्मनेपदपक्षे अव्रणयिष्यत अव्रणयिष्येताम् अव्रणयिष्यन्त अव्रणयिष्यथाः अव्रणयिष्येथाम् अव्रणयिष्यध्वम् अव्रणयिष्ये अव्रणयिष्यावहि अव्रणयिष्यामहि। ततः अग्रे धातुः भवति वर्णक्रियाविस्तारगुणवचनेषु इति।
वर्णक्रिया नाम वर्णनस्य करणं, विस्तारः, विस्तारस्य करणं, गुणवचनेषु नाम कस्यचित् गुणादीनां कथनम् इत्यादिषु अर्थेषु अयं धातुः भवति। तदेव अग्रे कथयन् वर्णक्रिया वर्णकरणं, सुवर्णं वर्णयति इति, नाम सुवर्णस्य वर्णनं करोति इति उदाहृत्य प्रदर्शयति। कथां वर्णयति, एवं खलु। विस्तृणाति इत्यर्थः, नाम विस्तृणाति नाम विस्तृतां करोति इति भावः। हरिं वर्णयति, स्तौति इत्यर्थः, एवं खलु इति अस्ति विशेषः। अतः एतस्य धातोः, एतस्मात् धातोः णिचि सति तत्र वर्णि इति धातुः जायते। अस्य लटिपरस्मैपदपक्षे णिचि अलोपे च सति वर्णि इति जायते। इदानीम् अत्रापि अवधानं कर्तव्यं, नाम अल्लोपादीनि प्रयोजनानि अत्र न सन्ति। अतः प्रकृते निजभावपक्षे अपि रूपाणि भवेयुः इति अहं चिन्तयामि। अस्तु, तत्र णिचि लटिपरस्मैपदपक्षे वर्णयति वर्णयतः वर्णयन्ति, वर्णयसि वर्णयथः वर्णयथ, वर्णयामि वर्णयावः वर्णयामः। आत्मनेपदपक्षे वर्णयते वर्णयेते वर्णयन्ते, वर्णयसे वर्णयेथे वर्णयध्वे, वर्णये वर्णयावहे वर्णयामहे। लीटिपरस्मैपदपक्षे वर्णयाञ्चकार वर्णयाञ्चक्रतुः वर्णयाञ्चक्रुः, वर्णयाञ्चकर्थ वर्णयाञ्चक्रतुः वर्णयाञ्चक्र, वर्णयाञ्चकार वर्णयाञ्चकृव वर्णयाञ्चकृम। भुविलिटि वर्णयां बभूव वर्णयां बभूवतुः वर्णयां बभूवुः, वर्णयां बभूविथ वर्णयां बभूवतुः वर्णयां बभूव, वर्णयां बभूव वर्णयां बभूविव वर्णयां बभूविम। असिलिटि वर्णयामास वर्णयामासतुः वर्णयामासुः, वर्णयामासिथ वर्णयामासथुः वर्णयामास, वर्णयामास वर्णयामासिव वर्णयामासिम। ततः आत्मनेपदपक्षे वर्णयाञ्चक्रे वर्णयाञ्चक्राते वर्णयाञ्चक्रिरे, वर्णयाञ्चकृषे वर्णयाञ्चक्राते वर्णयाञ्चकृढ्ढे, वर्णयाञ्चक्रे वर्णयाञ्चकृवहे वर्णयाञ्चकृमहे। लुटिपरस्मैपदपक्षे वर्णयिता वर्णयितारौ वर्णयितारः वर्णयितासि वर्णयितास्थः वर्णयितास्थ, वर्णयितास्मि वर्णयितास्वः वर्णयितास्मः। आत्मनेपदपक्षे वर्णयिता वर्णयितारौ वर्णयितारः वर्णयितासे वर्णयितासाथे वर्णयिताध्वे, वर्णयिताहे वर्णयितास्वहे वर्णयितास्महे। लृटिपरस्मैपदपक्षे वर्णयिष्यति वर्णयिष्यतः वर्णयिष्यन्ति, वर्णयिष्यसि वर्णयिष्यथः वर्णयिष्यथ, वर्णयिष्यामि वर्णयिष्यावः वर्णयिष्यामः। आत्मनेपदपक्षे वर्णयिष्यते वर्णयिष्येते वर्णयिष्यन्ते, वर्णयिष्यसे वर्णयिष्येथे वर्णयिष्यध्वे, वर्णयिष्ये वर्णयिष्यावहे वर्णयिष्यामहे। ततः लोटिपरस्मैपदपक्षे वर्णयतु वर्णयतात् वर्णयतां वर्णयन्तु, वर्णय वर्णयतात् वर्णयतं वर्णयत, वर्णयानि वर्णयाव वर्णयाम। आत्मनेपदपक्षे वर्णयतां वर्णयेतां वर्णयन्तां, वर्णयस्व वर्णयेथां वर्णयध्वं, वर्णयै वर्णयावहै वर्णयामहै। लङिपरस्मैपदपक्षे अवर्णयत् अवर्णयताम् अवर्णयन्, अवर्णयः अवर्णयतम् अवर्णयत, अवर्णयम् अवर्णयाव अवर्णयाम। आत्मनेपदपक्षे अवर्णयत अवर्णयेताम् अवर्णयन्त, अवर्णयथाः अवर्णयेथाम् अवर्णयध्वम्, अवर्णये अवर्णयावहि अवर्णयामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे वर्णयेत् वर्णयेतां वर्णयेयुः, वर्णयेः वर्णयेतं वर्णयेत, वर्णयेयं वर्णयेव वर्णयेम। आत्मनेपदपक्षे वर्णयेत वर्णयेयातां वर्णयेरन्, वर्णयेथाः वर्णयेयाथां वर्णयेध्वं, वर्णयेया वर्णयेवहि वर्णयेमहि।
ततः लङि परस्मैपदपक्षे तत्र नैव सत्यं लङि परस्मैपदपक्षे अवर्णयत् अवर्णयताम् अवर्णयन् अवर्णयः अवर्णयतम् अवर्णयत नैव लङ् प्रवृत्तः खलु विधिलिङ्गपि प्रवृत्तः। अधुना आशीलिङ्गः क्रमः अस्ति। अस्तु, तत्र परस्मैपदपक्षे वर्ण्यात् वर्ण्यास्तां वर्ण्यासुः वर्ण्याः वर्ण्यास्तं वर्ण्यास्ता वर्ण्यासं वर्ण्यास्व वर्ण्यास्म आत्मनेपदपक्षे वर्णयिषीष्ट वर्णयिषीयास्तां वर्णयिषीरन् वर्णयिषीष्ठाः वर्णयिषीयास्थां वर्णयिषीध्वं वर्णयिषीय वर्णयिषीवहि वर्णयिषीमहि। ततः लङि परस्मैपदपक्षे अववर्णत् अववर्णताम् अववर्णः अववर्णतम् अववर्णता अववर्णम् अववर्णाव अववर्णाम आत्मनेपदपक्षे अववर्णता अववर्णयताम् अववर्णन्ता अववर्णथाः अववर्णयथाम् अववर्णध्वम् अववर्णे अववर्णावहि अववर्णामहि। ततः लृङि परस्मैपदपक्षे अवर्णयिष्यत् अवर्णयिष्यताम् अवर्णयिष्यन् अवर्णयिष्यः अवर्णयिष्यतम् अवर्णयिष्यत अवर्णयिष्यम् अवर्णयिष्याव अवर्णयिष्याम आत्मनेपदपक्षे अवर्णयिष्यत अवर्णयिष्येताम् अवर्णयिष्यन्त अवर्णयिष्यथाः अवर्णयिष्येथाम् अवर्णयिष्यध्वम् अवर्णयिष्ये अवर्णयिष्यावहि अवर्णयिष्यामहि इति इमानि रूपाणि भवन्ति। णिजभावपक्षोऽपि यदि तर्हि तु तत्र वर्णति वर्णतः वर्णन्ति वर्णसि वर्णथः वर्णथा वर्णामि वर्णावः वर्णामः लिटि वर्णाञ्चकार वर्णाञ्चक्रतुः वर्णाञ्चक्रुः वर्णाञ्चकर्थ वर्णाञ्चक्रतुः वर्णाञ्चक्र वर्णाञ्चकार वर्णाञ्चकृव वर्णाञ्चकृम भूलिटि वर्णाम्बभूव वर्णाम्बभूवतुः वर्णाम्बभूवुः वर्णाम्बभूविथ वर्णाम्बभूवतुः वर्णाम्बभूव वर्णाम्बभूव वर्णाम्बभूविव वर्णाम्बभूविम। ततः असिलिटि वर्णामास वर्णामासतुः वर्णामासुः वर्णामासिथ वर्णामासतुः वर्णामासा वर्णामासा वर्णामासिव वर्णामासिव लुटि वर्णिता वर्णितारो वर्णितारः वर्णितासि वर्णितास्थः वर्णितास्था वर्णितास्मि वर्णितास्वः वर्णितास्मः लृटि वर्णिष्यति वर्णिष्यतः वर्णिष्यन्ति वर्णिष्यसि वर्णिष्यथः वर्णिष्यथ वर्णिष्यामि वर्णिष्यावः वर्णिष्यामः लोटि वर्णतु वर्णतात् वर्णतां वर्णन्तु वर्णवर्णतात् वर्णतं वर्णत वर्णानि वर्णाव वर्णाम लङि अवर्णत् अवर्णताम् अवर्णन् अवर्णः अवर्णतम् अवर्णत अवर्णम् अवर्णाव अवर्णाम इति वर्णयत् वर्णयतां वर्णेयुः वर्णेः वर्णयतं वर्णयता वर्णेयं वर्णेव वर्णेम आशिलिङि वर्ण्यात् वर्ण्यास्तां वर्ण्यासुः वर्ण्याः वर्ण्यास्तं वर्ण्यास्त वर्ण्यासं वर्ण्यास्व वर्ण्यास्म लुङि अवर्णीत् अवर्णिष्टाम् अवर्णिषुः अवर्णीः अवर्णिष्टम् अवर्णिष्ट अवर्णिषम् अवर्णिष्व अवर्णिष्म लृङि अवर्णिष्यत् अवर्णिष्यताम् अवर्णिष्यन् अवर्णिष्यः अवर्णिष्यतम् अवर्णिष्यत अवर्णिष्यम् अवर्णिष्याव अवर्णिष्याम इति इमानि अस्य धातोः रूपाणि वर्तन्ते। अग्रे प्रकृते गणसूत्रम् एकं भवति। तत्र उच्यते बहुलमेतन्निदर्शनम् व्याख्याता कथयति गणसूत्रमिदम् एतेषां कथादीनाम् अदन्तानां निदर्शनं पाठः इत्यर्थः कथयति तदाह अदन्तेति अदन्तधातु निदर्शनम् इत्यर्थः इत्युच्यते। नाम येषां धातूनां संख्यायाः निश्चयः नास्ति, नाम एतावन्त एव एते धातवः इति नास्ति, अन्येपि दृश्यन्ते इति कथयति। तदेव मूले उच्यते। व्याख्यातादौ कथयति बहुलग्रहणस्य फलमाः बाहुलकादिति मूले बाहुलकाद् अन्येपि बोध्याः इति अन्येपि सन्ति इति तत्र कथयति
तद्यथा पर्ण हरितभावे इति। पर्ण इति हरितभावार्थे वर्तते। कथयति अग्लोपित्वान् न सन्वत्वम् इति भावः। तत्र अपपर्णत् इति कथयति। अग्लोपित्वात् सन्वत्वं न भवति इति उच्यते। एवं खलु। तर्हि अस्य रूपाणि वदामः। बहुलग्रहणसामर्थ्यात् एतादृशः अन्येऽपि धातवः अत्र भवितुमर्हन्ति। ते द्वित्राः सङ्कलिताः सन्ति अत्र, तावदेव। अस्तु। णिचि अलोपे च सति पर्णि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे तत्र पर्णयति पर्णयतः पर्णयन्ति पर्णयसि पर्णयथः पर्णयथः पर्णयामि पर्णयावः पर्णयामः। ततः अग्रे आत्मनेपदपक्षे पर्णयते पर्णयेते पर्णयन्ते पर्णयसे पर्णयेथे पर्णयध्वे पर्णये पर्णयावहे पर्णयामहे। ततश्च लिटि परस्मैपदपक्षे पर्णयाञ्चकार पर्णयाञ्चक्रतुः पर्णयाञ्चक्रुः पर्णयाञ्चकर्था पर्णयाञ्चक्रतुः पर्णयाञ्चक्र पर्णयाञ्चकार पर्णयाञ्चकर पर्णयाञ्चकृप पर्णयाञ्चकृम। भुविलिटि पर्णयां बभूव पर्णयां बभूवतुः पर्णयां बभूवुः पर्णयां बभूविथ पर्णयां बभूवथुः पर्णयां बभूव पर्णयां बभूव पर्णयां बभूविव पर्णयां बभूविम। असिलिटि पर्णयामास पर्णयामासतुः पर्णयामासुः पर्णयामासिथ पर्णयामासथुः पर्णयामास पर्णयामास पर्णयामासिव पर्णयामासिम। आत्मनेपदपक्षे पर्णयाञ्चक्रे पर्णयाञ्चक्राते पर्णयाञ्चक्रिरे पर्णयाञ्चकृषे पर्णयाञ्चक्राथे पर्णयाञ्चकृड्वे पर्णयाञ्चक्रे पर्णयाञ्चकृवहे पर्णयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे पर्णयिता पर्णयितारौ पर्णयितारः नैव सत्यं पर्णयिता पर्णयितारौ पर्णयितारः पर्णयितासि पर्णयितास्थः पर्णयितास्था पर्णयितास्मि पर्णयितास्वः पर्णयितास्मः। आत्मनेपदपक्षे पर्णयिता पर्णयितारौ पर्णयितारः पर्णयितासे पर्णयितासाथे पर्णयिताद्वे पर्णयिताहे पर्णयितास्वहे पर्णयितास्महे। लृडि परस्मैपदपक्षे पर्णयिष्यति पर्णयिष्यतः पर्णयिष्यन्ति पर्णयिष्यसि पर्णयिष्यथः पर्णयिष्यथा पर्णयिष्यामि पर्णयिष्यावः पर्णयिष्यामः। आत्मनेपदपक्षे पर्णयिष्यते पर्णयिष्येते पर्णयिष्यन्ते पर्णयिष्यसे पर्णयिष्येथे पर्णयिष्यध्वे पर्णयिष्ये पर्णयिष्यावहे पर्णयिष्यामहे। ततः लोटि परस्मैपदपक्षे पर्णयतु पर्णयतात् पर्णयतां पर्णयन्तु पर्णय पर्णयतात् पर्णयतं पर्णयता पर्णयानि पर्णयाव पर्णयाम। आत्मनेपदपक्षे पर्णयतां पर्णयेतां पर्णयन्तां पर्णयस्व पर्णयेथां पर्णयध्वं पर्णयै पर्णयावहै पर्णयामहि। ततः लङि परस्मैपदपक्षे अपर्णयत् अपर्णयताम् अपर्णयन् अपर्णयः अपर्णयतम् अपर्णयत अपर्णयम् अपर्णयाव अपर्णयाम। आत्मनेपदपक्षे अपर्णयता अपर्णयेताम् अपर्णयन्त अपर्णयथाः अपर्णयेथाम् अपर्णयध्वम् अपर्णये अपर्णयावहि अपर्णयामहि। ततः विधिलिङि परस्मैपदपक्षे पर्णयेत् पर्णयेतां पर्णयेयुः पर्णयेः पर्णयेतं पर्णयेत पर्णयेयं पर्णयेव पर्णयेम। आत्मनेपदपक्षे पर्णयेता पर्णयेयातां पर्णयेरन् पर्णयेथाः पर्णयेयाथां पर्णयेध्वं पर्णयेय पर्णयेवहि पर्णयेमहि। ततः लिटि परस्मैपदपक्षे पर्णयाञ्चकार पर्णयाञ्चक्रतुः पर्णयाञ्चक्रुः पर्णयाञ्चकर्थ पर्णयाञ्चक्रतुः पर्णयाञ्चक्र पर्णयाञ्चकार पर्णयाञ्चकर पर्णयाञ्चकृप पर्णयाञ्चकृम। भुविलिटि पर्णयां बभूव पर्णयां बभूवतुः पर्णयां बभूवुः नैव लुटि उक्तानि आसन् खलु। सत्यं लोटि अपि उक्तानि
लङि लृङि चापि उक्तानि। इदानीम् आशिलिङ्गलकारः अस्ति खलु अग्रे, अहमेव क्रमभङ्गतां कृतवान्, क्षन्तव्यः। आं पर्ण्यात् पर्ण्यास्तां पर्ण्यासुः, पर्ण्याः पर्ण्यास्तं पर्ण्यास्ता, पर्ण्यासं पर्ण्यास्व पर्ण्यास्म। आत्मनेपदपक्षे पर्णयिषीष्टपर्णयिषीयास्तां पर्णयिषीरन्, पर्णयिषीष्ठाः पर्णयिषीयास्थां पर्णयिषीढ्वं, पर्णयिषीय पर्णयिषीवहि पर्णयिषीमहि। ततः लङि परस्मैपदपक्षे अपपर्ण क्षन्तव्यं लुङि परस्मैपदपक्षे अपपर्णत् इत्युक्तमेव खलु मूलेपि व्याख्यात्रापि। अपपर्णत् अपपर्णताम् अपपर्णन्, अपपर्णः अपपर्णतम् अपपर्णता, अपपर्णम् अपपर्णाव अपपर्णाम। आत्मनेपदपक्षे अपपर्णता अपपर्णयताम् अपपर्णन्ता, अपपर्णथाः अपपर्णयथाम् अपपर्णध्वम्, अपपर्णे अपपर्णावहि अपपर्णामहि। एवं खलु। लृङि परस्मैपदपक्षे अपर्णयिष्यत् अपर्णयिष्यताम् अपर्णयिष्यन्, अपर्णयिष्यः अपर्णयिष्यतम् अपर्णयिष्यता, अपर्णयिष्यम् अपर्णयिष्याव अपर्णयिष्याम। आत्मनेपदपक्षे अपर्णयिष्यता अपर्णयिष्येताम् अपर्णयिष्यन्ता, अपर्णयिष्यथाः अपर्णयिष्येथाम् अपर्णयिष्यध्वम्, अपर्णयिष्ये अपर्णयिष्यावहि अपर्णयिष्यामहि। ततः अग्रिमः धातुः भवति बिष्कदर्शने, 40-उत्तर-19-शततमः धातुः। दर्शनार्थकः। अस्य णिचि अलोपे च सति बिष्कि इति धातुः जायते। बिष्क् इति नास्ति, विष्क् इति, वकारादि दन्त्योष्ठ्यादिः अस्तु। तत्र लटि परस्मैपदपक्षे विष्कयति विष्कयतः विष्कयन्ति, विष्कयसि विष्कयत्थः विष्कयथ, विष्कयामि विष्कयावः विष्कयामः। आत्मनेपदपक्षे विष्कयते विष्कयेते विष्कयन्ते, विष्कयसे विष्कयेथे विष्कयध्वे, विष्कये विष्कयावहे विष्कयामहे। लिटि परस्मैपदपक्षे विष्कयाञ्चकार विष्कयाञ्चक्रतुः विष्कयाञ्चक्रुः, विष्कयाञ्चकर्थः विष्कयाञ्चक्रतुः विष्कयाञ्चक्र, विष्कयाञ्चकार विष्कयाञ्चकर विष्कयाञ्चकृभ विष्कयाञ्चकृभ। भुविलिटि विष्कयां बभूव विष्कयां बभूवतुः विष्कयां बभूवुः, विष्कयां बभूविथ विष्कयां बभूवथुः विष्कयां बभूव, विष्कयां बभूव विष्कयां बभूविव विष्कयां बभूविम। असिलिटि विष्कयामास विष्कयामासतुः विष्कयामासुः, विष्कयामासिथ विष्कयामासथुः विष्कयामास, विष्कयामास विष्कयामासिव विष्कयामासिम। ततः आत्मनेपदपक्षे विष्कयाञ्चक्रे विष्कयाञ्चक्राते विष्कयाञ्चक्रिरे, विष्कयाञ्चकृषे विष्कयाञ्चक्राथे विष्कयाञ्चकृढ्ढे, विष्कयाञ्चक्रे विष्कयाञ्चकृवहे विष्कयाञ्चकृभे। ततः लुटि परस्मैपदपक्षे विष्कयिता विष्कयितारौ विष्कयितारः विष्कयितासि विष्कयितास्थः विष्कयितास्था, विष्कयितास्मि विष्कयितास्वः विष्कयितास्मः। आत्मनेपदपक्षे विष्कयिता विष्कयितारौ विष्कयितारः विष्कयितासे विष्कयितासाथे विष्कयिताध्वे, विष्कयिताहे विष्कयितास्वहे विष्कयितास्महे। ततः लृटि परस्मैपदपक्षे विष्कयिष्यति विष्कयिष्यतः विष्कयिष्यन्ति, विष्कयिष्यसि विष्कयिष्यथः विष्कयिष्यथ, विष्कयिष्यामि विष्कयिष्यावः विष्कयिष्यामः। आत्मनेपदपक्षे विष्कयिष्यते विष्कयिष्येते विष्कयिष्यन्ते, विष्कयिष्यसे विष्कयिष्येथे विष्कयिष्यध्वे, विष्कयिष्ये विष्कयिष्यावहे विष्कयिष्यामहे। तथा लोटि परस्मैपदपक्षे विष्कयतु विष्कयतात् विष्कयतां विष्कयन्तु, विष्कय विष्कयतात् विष्कयतं विष्कयत, विष्कयाणि विष्कयाव विष्कयाम। आत्मनेपदपक्षे विष्कयतां विष्कयेतां विष्कयन्तां, विष्कयस्व विष्कयेथां विष्कयध्वं, विष्कयै विष्कयावहै विष्कयामहि। ततः लङि परस्मैपदपक्षे अविष्कयत् अविष्कयताम् अविष्कयन्, अविष्कयः अविष्कयतम् अविष्कयता, अविष्कयम् अविष्कयाव अविष्कयाम। आत्मनेपदपक्षे
अविष्कयता अविष्कयेताम् अविष्कयन्ता अविष्कयथाः अविष्कयेथाम् अविष्कयध्वम् अविष्कये अविष्कयावहि अविष्कयामहि। ततः विधिलिङ्गे परस्मैपदपक्षे विष्कयेत विष्कयेतां विष्कयेयुः विष्कयेः विष्कयेतं विष्कयेत विष्कयेयं विष्कयेव विष्कयेम। आत्मनेपदपक्षे विष्कयेत विष्कयेयातां विष्कयेरन् विष्कयेथाः विष्कयेयाथां विष्कयेध्वं विष्कयेय विष्कयेवहि विष्कयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे विष्क्यात् विष्क्यास्तां विष्क्यासुः विष्क्याः विष्क्यास्तं विष्क्यास्ता विष्क्यासं विष्क्यास्व विष्क्यास्म। आत्मनेपदपक्षे विष्कयिषीष्ट विष्कयिषीयास्तां विष्कयिषीरन् विष्कयिषीष्ठाः विष्कयिषीयास्थां विष्कयिषीढ्वं विष्कयिषीय विष्कयिषीवहि विष्कयिषीमहि। ततः लुङि परस्मैपदपक्षे अविविष्कत् अविविष्कताम् अविविष्कन् अविविष्कः अविविष्कतम् अविविष्कता अविविष्कम् अविविष्काव अविविष्काम। आत्मनेपदपक्षे अविविष्कता अविविष्केताम् अविविष्कन्त अविविष्कथाः अविविष्केथाम् अविविष्कध्वम् अविविष्के अविविष्कावहि अविविष्कामहि। ततः लृङि परस्मैपदपक्षे अविष्कयिष्यत् अविष्कयिष्यताम् अविष्कयिष्यन् अविष्कयिष्यः अविष्कयिष्यतम् अविष्कयिष्यता अविष्कयिष्यम् अविष्कयिष्याव अविष्कयिष्याम। आत्मनेपदपक्षे अविष्कयिष्यत अविष्कयिष्येताम् अविष्कयिष्यन्त अविष्कयिष्यथाः अविष्कयिष्येथाम् अविष्कयिष्यध्वम् अविष्कयिष्ये अविष्कयिष्यावहि अविष्कयिष्यामहि इति एतद्धातुतः विशेषः भवति। अग्रे धातुः वर्तते क्षिपप्रेरणे प्रेरणार्थकः एष धातुः भवति। अत्र णिचि अपि च अल्लोपे च सति क्षिपि इति धातुः भवति। तस्य लटि परस्मैपदपक्षे क्षिपयति क्षिपयतः क्षिपयन्ति क्षिपयसि क्षिपयत्थः क्षिपयथ क्षिपयामि क्षिपयावः क्षिपयामः। आत्मनेपदपक्षे क्षिपयते क्षिपयेते क्षिपयन्ते क्षिपयसे क्षिपयेथे क्षिपयध्वे क्षिपये क्षिपयावहे क्षिपयामहे। ततः लिटि परस्मैपदपक्षे क्षिपयाञ्चकार क्षिपयाञ्चकृतुः क्षिपयाञ्चक्रुः क्षिपयाञ्चकर्थ क्षिपयाञ्चकृतुः क्षिपयाञ्चक्र क्षिपयाञ्चकार क्षिपयाञ्चकर क्षिपयाञ्चकृव क्षिपयाञ्चकृम। भुवि लिटि क्षिपयां बभूव क्षिपयां बभूवतुः क्षिपयां बभूवुः क्षिपयां बभूविथ क्षिपयां बभूवथुः क्षिपयां बभूव क्षिपयां बभूव क्षिपयां बभूविव क्षिपयां बभूविम। असि लिटि क्षिपयामास क्षिपयामासतुः क्षिपयामासुः क्षिपयामासिथ क्षिपयामासथुः क्षिपयामास क्षिपयामास क्षिपयामासिव क्षिपयामासिम। आत्मनेपदपक्षे क्षिपयाञ्चक्रे क्षिपयाञ्चक्राते क्षिपयाञ्चक्रिरे क्षिपयाञ्चकृषे क्षिपयाञ्चक्राथे क्षिपयाञ्चकृढ्वे क्षिपयाञ्चक्रे क्षिपयाञ्चकृवहे क्षिपयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे क्षिपयिता क्षिपयितारौ क्षिपयितारः क्षिपयितासि क्षिपयितास्थः क्षिपयितास्था क्षिपयितास्मि क्षिपयितास्वः क्षिपयितास्मः। आत्मनेपदपक्षे क्षिपयिता क्षिपयितारौ क्षिपयितारः क्षिपयितासि क्षिपयितासे क्षिपयितासाथे क्षिपयिताध्वे क्षिपयिताहे क्षिपयितास्वहे क्षिपयितास्महे। लृटि परस्मैपदपक्षे क्षिपयिष्यति क्षिपयिष्यतः क्षिपयिष्यन्ति क्षिपयिष्यसि क्षिपयिष्यथः क्षिपयिष्यथ क्षिपयिष्यामि क्षिपयिष्यावः क्षिपयिष्यामः। आत्मनेपदपक्षे क्षिपयिष्यते क्षिपयिष्येते क्षिपयिष्यन्ते क्षिपयिष्यसे क्षिपयिष्येथे क्षिपयिष्यध्वे क्षिपयिष्ये क्षिपयिष्यावहे क्षिपयिष्यामहे। तथा लोटि परस्मैपदपक्षे क्षिपयतु क्षिपयतात् क्षिपयतां क्षिपयन्तु क्षिपय क्षिपयतात् क्षिपयतं क्षिपयत
क्षिपयाणि क्षिपयाव क्षिपयाम आत्मनेपदपक्षे। क्षिपयतां क्षिपयेतां क्षिपयन्तां क्षिपयस्व क्षिपयेथां क्षिपयध्वं क्षिपयै क्षिपयावहै क्षिपयामहै। ततः आत्मनेपद लङि परस्मैपदपक्षे अक्षिपयत् अक्षिपयताम् अक्षिपयन् अक्षिपयः अक्षिपयतम् अक्षिपयता अक्षिपयम् अक्षिपयाव अक्षिपयाम आत्मनेपदपक्षे अक्षिपयता अक्षिपयेताम् अक्षिपयन्ता अक्षिपयथाः अक्षिपयेथाम् अक्षिपयध्वम् अक्षिपये अक्षिपयावहि अक्षिपयामहि। ततः विधिलिङि परस्मैपदपक्षे क्षिपयेत् क्षिपयेता क्षिपयेत् क्षिपयेतां क्षिपयेयुः क्षिपयेः क्षिपयेतं क्षिपयेता क्षिपयेयं क्षिपयेव क्षिपयेम आत्मनेपदपक्षे क्षिपयेता क्षिपयेयातां क्षिपयेरन् क्षिपयेथाः क्षिपयेयाथां क्षिपयेध्वं क्षिपयेय क्षिपयेवहि क्षिपयेमहि। ततः आशीलिङि परस्मैपदपक्षे क्षिप्यात् क्षिप्यास्तां क्षिप्यासुः क्षिप्याः क्षिप्यास्तं क्षिप्यास्ता क्षिप्यासं क्षिप्यास्व क्षिप्यास्म आत्मनेपदपक्षे क्षिपयिषीष्ट क्षिपयिषीयास्तां क्षिपयिषीरन् क्षिपयिषीष्ठाः क्षिपयिषीयास्थां क्षिपयिषीढ्वं क्षिपयिषीय क्षिपयिषीवहि क्षिपयिषीमहि। ततः आम् लुङि परस्मैपदपक्षे अचिक्षिपत् अचिक्षिपताम् अचिक्षिपन् अचिक्षिपः अचिक्षिपतम् अचिक्षिपता अचिक्षिपम् अचिक्षिपाव अचिक्षिपाम आत्मनेपदपक्षे अचिक्षिपता अचिक्षिपेताम् अचिक्षिपन्ता अचिक्षिपथाः अचिक्षिपेथाम् अचिक्षिपध्वम् अचिक्षिपे अचिक्षिपावहि अचिक्षिपामहि। ततः लृङि परस्मैपदपक्षे अक्षिपयिष्यत् अक्षिपयिष्यताम् अक्षिपयिष्यन् अक्षिपयिष्यः अक्षिपयिष्यतम् अक्षिपयिष्यत अक्षिपयिष्यम् अक्षिपयिष्याव अक्षिपयिष्याम आत्मनेपदपक्षे अक्षिपयिष्यत अक्षिपयिष्येताम् अक्षिपयिष्यन्त अक्षिपयिष्यथाः अक्षिपयिष्येथाम् अक्षिपयिष्यध्वम् अक्षिपयिष्ये अक्षिपयिष्यावहि अक्षिपयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः अस्ति वासनिवासे इति उपान्तिमः धातुः इति अहं भावयामि। अग्रे तु गणसूत्राणि सिद्धान्ताः च केचन सन्ति, अन्तिमः च धातुः अपि वर्तते। अस्तु, तत्र क्षिपधातौ व्याख्यात्रापि उक्तमासीत् किमिति चेत् प्रेरणे क्षिपप्रेरणे क्षिपयति अग्लोपस्य स्थानिवत्वान् न गुणः एवम् अग्रेपि। अस्तु, वसनिवासे वसयति खलु अदन्तत्वान् नोपधः वृद्धिः इति कथयति। आन्दोलयति इत्यादौ अदन्तत्वेन अग्लोपित्वान् नोपधः ह्रस्वः इति। आम्, तद् वयम् अग्रे द्रक्ष्यामः। आदौ आन्दोलयति इत्यादि विचारं पश्चात् पश्यामः। आदौ वस इति धातोः रूपाणि कथयामः, ततः तुत्थ इत्येतस्यापि। अस्तु, तत्र णिचि अलोपे च सति वासि इति धातुः जायते, अतः लटि परस्मैपद क्षन्तव्यः वसि इति धातुः जायते, यतोहि उपधः वृद्धिस्तु न भवति अल्लोपस्य स्थानिवत्वात्। तत्र लटि परस्मैपदपक्षे वसयति वसयतः वसयन्ति वसयसि वसयत्थः वसयथ वसयामि वसयावः वसयामः आत्मनेपदपक्षे वसयते वसयेते वसयन्ते वसयसे वसयेथे वसयध्वे वसये वसयावहे वसयामहे लिटि परस्मैपदपक्षे वसयांचकार वसयांचक्रतुः वसयांचक्रुः वसयांचकर्थ वसयांचक्रतुः वसयांचक्र वसयांचकार वसयांचक्र वसयांचक्रुव वसयांचक्रुम। ततः भुविलिटि वसयां बभूव वसयां बभूवतुः वसयां बभूवुः वसयां बभूविथ वसयां बभूवथुः वसयां बभूव वसयां बभूव वसयां बभूविव वसयां बभूविम। सिलिटि वसयामास वसयामासतुः वसयामासुः वसयामासिथ वसयामासथुः वसयामास वसयामास वसयामासिव वसयामासिम। ततः
आत्मनेपदपक्षे लिटि वसयाञ्चक्रे वसयाञ्चक्राते वसयाञ्चक्रिरे वसयाञ्चकृषे वसयाञ्चक्राथे वसयाञ्चकृड्वे वसयाञ्चक्रे वसयाञ्चकृवहे वसयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे वसयिता वसयितारौ वसयितारः वसयितासि वसयितास्थः वसयितास्था वसयितास्मि वसयितास्वः वसयितास्मः। आत्मनेपदपक्षे वसयिता वसयितारौ वसयितारः वसयितासे वसयितासाथे वसयिताद्वे वसयिताहे वसयितास्वहे वसयितास्महे। ततः लृटि परस्मैपदपक्षे वसयिष्यति वसयिष्यतः वसयिष्यन्ति वसयिष्यसि वसयिष्यथः वसयिष्यथ वसयिष्यामि वसयिष्यावः वसयिष्यामः। आत्मनेपदपक्षे वसयिष्यते वसयिष्येते वसयिष्यन्ते वसयिष्यसे वसयिष्येथे वसयिष्यद्वे वसयिष्ये वसयिष्यावहे वसयिष्यामहे। ततः लोटि परस्मैपदपक्षे वसयतु वसयतात् वसयतां वसयन्तु वसय वसयतात् वसयतं वसयता वसयानि वसयाव वसयाम। आत्मनेपदपक्षे वसयतां वसयेतां वसयन्तां वसयस्व वसयेथां वसयध्वं वसयै वसयावहै वसयामहै। लङि परस्मैपदपक्षे अवसयत् अवसयताम् अवसयन् अवसयः अवसयतम् अवसयत अवसयम् अवसयाव अवसयाम। आत्मनेपदपक्षे अवसयत अवसयेताम् अवसयन्ता अवसयथाः अवसयेथाम् अवसयध्वम् अवसये अवसयावहि अवसयामहि। ततः विधिलिङि परस्मैपदपक्षे वसयेत् वसयेतां वसयेयुः वसयेः वसयेतं वसयेत वसयेयं वसयेव वसयेम। आत्मनेपदपक्षे वसयेत वसयेयातां वसयेरन् वसयेथाः वसयेयाथां वसयेध्वं वसयेय वसयेवहि वसयेमहि। ततः आशीलिङि परस्मैपदपक्षे वस्यात् वस्यास्तां वस्यासुः वस्याः वस्यास्तं वस्यास्ता वस्यासं वस्यास्व वस्यास्म। आत्मनेपदपक्षे वसयिषीष्ट वसयिषीयास्तां वसयिषीरन् वसयिषीष्ठाः वसयिषीयास्थां वसयिषीढ्वं वसयिषीय वसयिषीवहि वसयिषीमहि। ततः लुङि परस्मैपदपक्षे अववसत् अववसताम् अववसन् अववसः अववसतम् अववसता अववसम् अववसाव अववसाम। आत्मनेपदपक्षे अववसता अववसेताम् अववसन्त अववसथाः अववसेथाम् अववसध्वम् अववसे अववसावहि अववसामहि। ततः लृङि परस्मैपदपक्षे अवसयिष्यत् अवसयिष्यताम् अवसयिष्यन् अवसयिष्यः अवसयिष्यतम् अवसयिष्यत अवसयिष्यम् अवसयिष्याव अवसयिष्याम। आत्मनेपदपक्षे अवसयिष्यत अवसयिष्येताम् अवसयिष्यन्त अवसयिष्यथाः अवसयिष्येथाम् अवसयिष्यध्वम् अवसयिष्ये अवसयिष्यावहि अवसयिष्यामहि। ततः अग्रे तुत्थ आवरणेन संख्यानिर्देशपूर्वकः कौमुद्याम् अयम् अन्तिमः धातुः वर्तते। अग्रे अन्येपि उक्ताः वर्तन्ते। अस्तु, तत्र तुत्थ इत्यस्य इत्येतस्मात् धातोः णिचि अल्लोपे च सति तुत्थि इति धातुः सम्भवति इति भवति। तस्य लटि परस्मैपदपक्षे तुत्थयति तुत्थयतः तुत्थयन्ति तुत्थयसि तुत्थयथः तुत्थयथ तुत्थयामि तुत्थयावः तुत्थयामः। आत्मनेपदपक्षे तुत्थयते तुत्थयेते तुत्थयन्ते तुत्थयसे तुत्थयेथे तुत्थयध्वे तुत्थये तुत्थयावहे तुत्थयामहे। ततः लिटि परस्मैपदपक्षे तुत्थयाञ्चकार तुत्थयाञ्चक्रतुः तुत्थयाञ्चक्रुः तुत्थयाञ्चकर्थ तुत्थयाञ्चक्रतुः तुत्थयाञ्चक्र तुत्थयाञ्चकार तुत्थयाञ्चकर तुत्थयाञ्चकृव तुत्थयाञ्चकृम। ततः अग्रे भुविलिटि तुत्थयां बभूव तुत्थयां बभूवतुः तुत्थयां बभूवुः तुत्थयां बभूविथ तुत्थयां बभूवथुः तुत्थयां बभूव तुत्थयां बभूव तुत्थयां बभूविव तुत्थयां बभूविम। असिलिटि तुत्थयामास तुत्थयामासतुः तुत्थयामासुः
तुत्थयामासिथ तुत्थयामासथुः तुत्थयामास तुत्थयामास तुत्थयामासिव तुत्थयामासिम. आत्मनेपदपक्षे लिटि तुत्थयाञ्चक्रे तुत्थयाञ्चक्राते तुत्थयाञ्चक्रिरे तुत्थयाञ्चकृषे तुत्थयाञ्चक्राथे तुत्थयाञ्चकृड्वे तुत्थयाञ्चक्रे तुत्थयाञ्चकृवहे तुत्थयाञ्चकृमहे. लुटि परस्मैपदपक्षे तुत्थयिता तुत्थयितारौ तुत्थयितारः तुत्थयितासि तुत्थयितास्थः तुत्थयितास्थ तुत्थयितास्मि तुत्थयितास्वः तुत्थयितास्मः. आत्मनेपदपक्षे तुत्थयिता तुत्थयितारौ तुत्थयितारः तुत्थयितासे तुत्थयितासाथे तुत्थयिताद्वे तुत्थयिताहे तुत्थयितास्वहे तुत्थयितास्महे. ततः लृटि परस्मैपदपक्षे तुत्थयिष्यति तुत्थयिष्यतः तुत्थयिष्यन्ति तुत्थयिष्यसि तुत्थयिष्यथः तुत्थयिष्यथः तुत्थयिष्यामि तुत्थयिष्यावः तुत्थयिष्यामः. आत्मनेपदपक्षे तुत्थयिष्यते तुत्थयिष्येते तुत्थयिष्यन्ते तुत्थयिष्यसे तुत्थयिष्येथे तुत्थयिष्यध्वे तुत्थयिष्ये तुत्थयिष्यावहे तुत्थयिष्यामहे. ततः लोटि परस्मैपदपक्षे तुत्थयतु तुत्थयतात तुत्थयतां तुत्थयन्तु तुत्थय तुत्थयतात तुत्थयतं तुत्थयता तुत्थयानि तुत्थयाव तुत्थयाम. आत्मनेपदपक्षे तुत्थयतां तुत्थयेतां तुत्थयन्तां तुत्थयस्व तुत्थयेथां तुत्थयध्वं तुत्थयै तुत्थयावहै तुत्थयामहै. ततः लुङि नैव लङि परस्मैपदपक्षे अतुत्थयत् अतुत्थयताम् अतुत्थयन् अतुत्थयः अतुत्थयतम् अतुत्थयता अतुत्थयम् अतुत्थयाव अतुत्थयाम. आत्मनेपदपक्षे अतुत्थयता अतुत्थयेताम् अतुत्थयन्ता अतुत्थयथाः अतुत्थयेथाम् अतुत्थयध्वम् अतुत्थये अतुत्थयावहि अतुत्थयामहि. ततः विधिलिङि परस्मैपदपक्षे तुत्थयेत् तुत्थयेतां तुत्थयेयुः तुत्थयेः तुत्थयेतं तुत्थयेता तुत्थयेयं तुत्थयेव तुत्थयेम. आत्मनेपदपक्षे तुत्थयेत तुत्थयेयातां तुत्थयेरन् तुत्थयेथाः तुत्थयेयाथां तुत्थयेध्वन् तुत्थयेय तुत्थयेवहि तुत्थयेमहि. ततः आशीलिङि परस्मैपदपक्षे तुथ्यात् तुथ्यास्तां तुथ्यासुः तुथ्याः तुथ्यास्तं तुथ्यास्ता तुथ्यासं तुथ्यास्व तुथ्यास्म. आत्मनेपदपक्षे तुत्थयीषीष्ट तुत्थयीषीयास्तां तुत्थयीषीरन् तुत्थयीषीष्ठाः तुत्थयीषीयास्थां तुत्थयीषीढ्वं तुत्थयीषीय तुत्थयीषीवहि तुत्थयीषीमहि. ततः लुङि परस्मैपदपक्षे अतुतुत्थत् अतुतुत्थताम् अतुतुत्थन् अतुतुत्थः अतुतुत्थतम् अतुतुत्थता अतुतुत्थम् अतुतुत्थाव अतुतुत्थाम. आत्मनेपदपक्षे अतुतुत्थता अतुतुत्थेताम् अतुतुत्थन्ता अतुतुत्थथाः अतुतुत्थेथाम् अतुतुत्थध्वम् अतुतुत्थे अतुतुत्थावहि अतुतुत्थामहि. ततः लृङि परस्मैपदपक्षे अतुत्थयिष्यत् अतुत्थयिष्यताम् अतुत्थयिष्यन् अतुत्थयिष्यः अतुत्थयिष्यतम् अतुत्थयिष्यता अतुत्थयिष्यम् अतुत्थयिष्याव अतुत्थयिष्याम. आत्मनेपदपक्षे अतुत्थयिष्यता अतुत्थयिष्येताम् अतुत्थयिष्यन्ता अतुत्थयिष्यथाः अतुत्थयिष्येथाम् अतुत्थयिष्यध्वम् अतुत्थयिष्ये अतुत्थयिष्यावहि अतुत्थयिष्यामहि. इति इमानि रूपाणि अस्य धातोः भवन्ति. इतोपि अत्र गणे केचन विचाराः सन्ति कानिचन गणसूत्राणि च सन्ति. तेषां सर्वेषामपि विमर्शः अस्माभिः अग्रिमे पाठे करिष्यते. अद्यतनपाठस्तु तावत् अत्रैव उपसंहृतिं प्रति नीयते. मङ्गलं कुर्मः. श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः. एवञ्च चुरादिप्रकरणस्य अस्य
पञ्चपञ्चाशः एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।